ॐ अस्त्राय फट्। ॐ गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले सिमिं कुरुम। ॐ अपवित्र पवित्रो वेतस्य वामदेव ऋषि विष्णुर्देवता गायत्री छन्द हृदय पवित्र करणे विनियोगः। ॐ अपवित्र पवित्रो वा सर्वावस्थां गतोऽपि वा या स्मरेत् पुण्डरीकाक्षं सा भव्यन्तरः शुचिः। ॐ पृथ्वीति मन्त्रस्य मेरुपृष्ठे सूतलं छन्दा कुर्मो देवता आसन पवित्र करणे विनियोगः। पृथ्वी तया दिता लोका देवी तं विष्णुना दत्तं च धारय मम देवी पवित्रं कुरु च आसनम्। ॐ पवित्रेस्त्यो वैष्णव्यो सवितुर्वा प्रसव उत्पुनाम्य च छिद्रेण पवित्रेण सूर्यस्य रश्मि पवित्रपदे पवित्रपतस्य यत्कामः पुनः तच्चके यमः। ॐ केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविंदाय नमः, वैष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाय नमः, दामोदराय नमः, वासुदेवाय नमः, संकर्षणाय नमः, प्रद्युम्नाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, अद्योगजाय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, पेन्द्राय नमः, हरे नमः, कृष्णाय नमः। ॐ केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविंदाय नमः, वैष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाय नमः, दामोदराय नमः, वासुदेवाय नमः, संकर्षणाय नमः, प्रद्युम्नाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, अद्योगजाय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, पेन्द्राय नमः, हरे नमः, कृष्णाय नमः। ॐ तद्विष्णु परं पदं सदा पश्यन्ति सूर्यदेव चक्षु आतितं तद्विपर्सु विपन्नवो जाग्रवान् च स समिन्दते विष्णुर्यत् परं पदम्। ॐ अस्त्राय फट्। ॐ पुष्पे पुष्पे महापुष्पे सुपुष्पे पुष्पसंभवे पुष्पे चयावर्कीणे चाहुं फट् स्वाहा। ॐ दीपज्योति परब्रह्मा दीपज्योतिर्जनार्दना दीपो हर्तु मे पापं दीपज्योतिर्नमस्तुते शुभं करोतु कल्याणम् आरोग्यं सुखसंपदं शत्रुबुद्धिविनाशाय दीपज्योतिर्नमस्तुते। स्वप्रकाशो महातेजा सर्वस्तिमिरापः साभ्यन्तरः ज्योतिर्दीपोऽयं प्रतिगृह्यताम्। ॐ दीपेश्वराय नमः। ॐ फणासजलशेखरं धृतस्वर्णकुञ्जप्रभं सब्रजभूषणं नवसरोजरक्तेषणं स्वर्णमुक्तोजलं सकलवाञ्छिताप्रदं नमामि शिरसासुरासुरनमस्कृत्यं वासुकिं सहस्रवक्त्रं द्विसहस्रजीवं पिशाङ्गनेत्रं कपिलाक्षुकाड्यं विषायोधं प्रज्वलं दष्टबाहुं तमनगराजं प्रणतोऽस्मि नित्यमा सहस्रशीर्षं जगदेककुण्डलं पीताम्बरं ध्रुवं सहस्रलोचनं उदारवीर्यं विष्टष्टकाननं नमाम्यमनन्तं भुवनेकनाथम् अनन्तं वासुकीशेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं कालीयं ततः। ॐ अज्ञानं तिमिरन्धस्य ज्ञानञ्जनं शलाकया चक्षुरुमिलितं येन तस्मै श्रीगुरुवे नमः। वन्देऽहं श्रीगुरु श्रीयुत्पदकमलं श्रीगुरुर्वैष्णवाञ्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं सावधेतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखावितांश एषा पुष्पाञ्जलिं। नमो ॐ विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पश्चात्यदेशतारिणे एषा पुष्पाञ्जलिं। ॐ गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्मा तस्मै श्री गुरुवे नमः। ॐ गुरुवे नमः, परम गुरुभ्यो नमः, मदान्तीर्थ माधवाचार्य नमः, वेदव्यासाय नमः, भारते नमः, सरस्वते नमः, वायवे नमः, ब्रह्मणे नमः, लक्ष्मे नमः, नारायणाय नमः, हरये नमः, ॐ वासुदेवाय नमः। ॐ गणानां तं गणपति हवामहे कविं कविपमश्रवं ज्येष्ठराजं ब्रह्मणपत आना शृणुमति साधनम्। ॐ विघ्नेश्वराय नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयातः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नः कुरु मे देवा शुभकार्येषु सर्वदा। यत्पादपल्लवं युगं विनिधाय कौम्बा दन्देपणं समस गणाधिराजा विघ्नं विहन्तु मल्मस्य जगत्रयस्य गोविन्दमादिपुरुषं तमहं भजामि। ॐ लं आकाशात्मने पुष्पं कल्पयामि, हम पृथ्वी आत्मने गंधं कल्पयामि, यम वायवे आत्मने धूपं कल्पयामि, रमग्ने आत्मने दीपं कल्पयामि, वम अमृतात्मने नैवेद्यं कल्पयामि। सर्वो उपचारान्ते अक्षतां पुष्पं समर्पयामि। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातः। ओम। ओम गोविंद गोविंद गोविंद। ओम तत्स श्रीमद्भगवत आज्ञा भगवत रूपेण अहं जय भारद्वाज नामधेयस्य भारद्वाज गोत्रोत्पन्नस्य अद्ब्राह्मणादित्य प्रतिश्री श्वेतवराह कल्पे अष्टाविशान्तित्मे कलियुगे कलिप्रथम संध्यायं वैवस्वत मन्मन्त्रे विश्ववासुनाम संवत्सरे दक्षिणायन काले वर्षा ऋतुवे श्रावण मासे कृष्णपक्षे अमावस्यातिथौ गुरुवार वासरे पुनर्वसु नक्षत्रे शुभ योगे शुभकरणे भूमंडले जम्बूद्वीपे भरतखंडे भारतवर्षे उत्तरप्रदेशे मथुरामंडले वृंदावन धामने यमुना पश्चिम तटीरे सुमेरु मेदि भूतस्य दक्षिण कोणे मम यजमानस्य जोगो जॉर्जी नामधेयस्य कोलिगिना अन्ना नामनेयस्य एलेना एलागिना नामनेयस्य मिखाइल बेगमा नामनेयस्य स्वेतलाना कुज़नेत्सोवा नामनेयस्य यूलिया पाइचा नामनेयस्य ओक्साना बुडजिन्स्काया नामनेयस्य एकातेरिना लिसोवेत्स नामनेयस्य गवरिश्चुक यूलिया नामनेयस्य आर्टेम मोसेचुक नामधेयस्य एलेना शुबोडर नामधेयस्य ज़्वादोवस्काया कीरा नामनेयस्य कुम्प्या ओल्गा नामनेयस्य कोमाश्को अन्ना नामधेयस्य अलेक्जेंडर नामधेयस्य श्वेतलाना मार्कोवा नामधेयस्य आइरिन सावुनोव नामधेयस्य लिंकोवः एकातेरिना नामधेयस्य पंजन्यास्कोव सर्गई नामधेयस्य तात्याना मतवेयुश्किन नामनेयस्य उक्लेबा डेविड नामधेयस्य आर्किपेंको तात्याना नामनेयस्य यूरासोवः एकातेरिना नामनेयस्य वासिल्केविच अलेक्जेंडर नामधेयस्य लोजिन्स्काया अन्ना नामनेयस्य शुटकिना मरीना नामनेयस्य अनास्तासिया टिमोफीवा नामनेयस्य ओक्साना इवानोवा नामनेयस्य धर्मेन्द्र सवानी नामधेयस्य कुचबिलेक मेर्ट नामधेयस्य ओलेसः डब नामधेयस्य मम सकल यजमान पितरः श्री श्री मम सकल यजमान पितरः कश्यप गोत्रोत्पन्नस्य सर्व अभिष्ट सिद्ध्यार्थं श्री श्री अमावस्या तिथि निमित्ते श्री पितृतर्पण पिंडदान कर्मणाख्यं कर्मणि अहं ब्राह्मण रूपेण संकल्पेन भगवतलेन भगवतीण भगवत्कर्मणा भगवतेजसा भगवद्वित्यतं श्रुति स्मृति प्राणोक्ति फल प्राप्तार्थं श्री श्री गदाधर विष्णु निमित्ते श्री श्री अमावस्या तिथि निमित्ते अहं ब्राह्मण रूपेण मम यजमान प्रतिनिधि रूपेण संकल्प करिष्यामि। संकल्प सिद्धिरस्तु, संकल्प सिद्धिरस्तु, संकल्प सिद्धिरस्तु। ओम ओम हरिः ओम। ओम शं नो मित्र शं वरुणा शं नो भवत्वर्यमा शं नो इंद्रो बृहस्पति शं नो विष्णुरुरुक्रमा नमो ब्रह्मणे नमस्ते वायो तमेव प्रत्यक्षं ब्रह्मासि तमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु मामवतु वक्तारम्। ओम शांति शांति शांति। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विष्वावहे। ओम शांति शांति शांति। ॐ पूर्णमदः पूर्णमिदं पूर्णस्य पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। ॐ तच्चं यो रावणीमहे गातुं यज्ञय गातुं यज्ञवद्देवी स्वस्तिरस्तु न स्वस्तिर्मानुषेभ्यम् ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ॐ ध्यायो शान्तिरन्तरिक्ष शान्तिर्पृथिवी शान्तिरापः शान्तिर्वायु शान्तिरौषधः शान्तिर्वनस्पतः शान्ति लोका शान्तिर्ब्राह्मणा शान्तिर्वैष्णवा शान्ति शान्तिरस्तु धृतरस्तु। ॐ शान्तिः शान्तिः शान्तिः। ॐ स्वस्ति नो गोविन्द स्वस्ति नो अच्युतानन्दो स्वस्ति नो वासुदेवः विष्णुर्ददातु स्वस्ति नो नारायणो नरो वे स्वस्ति नो पद्मनाभः पुरुषोत्तमो ददातु स्वस्ति नो विश्वक्षेण विश्वेश्वराः स्वस्ति नो ऋषिकेशो हरिर्ददातुः। ॐ स्वस्ति नो इन्द्रो वृद्धश्वाः स्वस्ति नो पूषा विश्ववेदाः स्वस्ति नो स्तारिक्षो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु। अनेन स्वस्तिकेन विश्वर्ददातुः। अत्सि कुस्मपमेह कान्तिर्यमुनाकूलकदं मूलवर्ति नवगोपवधुविलासशाली वितनोतु नो मङ्गलानि। कृष्ण करोतु कल्याणं कंस कुञ्जर केसरी कालिन्दी जल कल्लोलल कोलाल कुतूहला माधव माधव वाची माधव माधव हृदयस्मति साधव सर्वे सर्वे कार्येषु माधवं लाभस्तेषा जयस्तेषा कुतस्तेषा पराभव एषामिन्दवरश्यामो हृदयस्थो जनार्दन। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदन मङ्गलं ऋषिकेशोऽयं मङ्गलाय तनो हरि। विष्णु उच्चारण मात्रेण कृष्णस्य स्मरणाद्वरे सर्वविघ्नानि नश्यन्ति मङ्गलाय शन संशया। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृन्दः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। ॐ शशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभयश्रियं नमामि विष्णु शिरसा चतुर्भुजं। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृदयात्यगम्यं वन्दे विष्णुभव्यहरं सर्वलोकैकनाथं। शुक्लाम्बरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। ॐ सहस्रशीर्षं देवं विश्वाक्षरं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं पदं विश्वता परमा नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषं तद्वयमुपजीवितं पतिं विश्वस्य आत्मेश्वरं शाश्वतं शिवमुच्यतं नारायणं महागेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मनारायण परा नारायण परब्रह्म तत्त्वं नारायण परा यत्किञ्चित् जगत्सर्वं दृश्यते श्रूयते अन्तर्बहिः च तत्सर्वं व्यापे नारायणा स्थिता अन्त्यमुभ्यं कविगुं समोदेन्द शिवशम्भुवं पद्मकोशा प्रतीकाङ्क्षं हृदयं चाप्यधोमुखम् अधोनिष्ठा वेस्त्यान्ते नाभ्यामुपतिष्ठति ज्वालामालकुलं भाति विश्वस्यायतनं महत् सन्ततग्गं शिलाभिष्टुलम्बितकोशसन्निभं तस्यान्ते श्रीरङ्गं तस्मिन् सर्वप्रतिष्ठितं तस्य मध्यन्महान् अग्निर्विश्वाचि विश्वतोमुखा सोऽग्रभुग्विभजन्तिष्ठा नाहारामजरकवि तीर्यगुद्मदशाही रस्मय तस्य सन्तता सन्तापि सह देहमापातदलमस्तका तस्य वन्महिषिकाहे अरण्योद्भाव्यवस्था नीलतोयद्मध्यसाहि द्युलेखे भास्वरा निवारा शुक्वत्यान्वी पीता भासतृणोपमा तस्य शिखाय मध्ये परमात्मा व्यवस्थिता स ब्रह्मशा शिव स हरिसेनेन स्वक्षरं परमं सुरढितङ्गं सत्यं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वे नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ ॐ ब्रह्मादया ऋषियासनकादया आगच्छन्तु महाभागा ब्रह्माण्डधरवर्तना वृष्टिरचेरुष्टमे पापमानामृताश्मुपागमा वृष्टिरचेरुष्टमे पापमानामृताश्मुपागमा वृष्टिरचेरुष्टमे पापमानामृताश्मुपागमः। ॐ ॐ ॐ अग्निस्तृप्यतां विष्णुस्तृप्यतां ब्रह्मा तृप्यतां रुद्रस्तृप्यताम् ॐ प्रजापति तृप्यताम् ॐ वेदस्तृप्यन्ताम् ॐ सर्वाणि छन्दांसि तृप्यन्ताम् ॐ द्विवेदस्तृप्यन्ताम् ॐ कारा तृप्यताम् ॐ वषट्कारा तृप्यताम् ॐ ऋष्यस्तृप्यन्ताम् ॐ बृहस्तृप्यन्ताम् ॐ सावित्री तृप्यताम् ॐ यज्ञस्तृप्यन्तां धावा पृथ्वी तृप्यताम् ॐ अन्तरिक्षाणि तृप्यताम् ॐ अहोरात्राणि तृप्यताम् ॐ साङ्ख्यस्तृप्यन्ताम् ॐ समुद्रस्तृप्यन्ताम् ॐ नद्यस्तृप्यन्ताम् ॐ गिरियस्तृप्यन्ताम् ॐ सिद्ध्यस्तृप्यन्ताम् ॐ क्षेत्र औषधि वनस्पत गन्ध गन्धर्व अप्सरा तृप्यन्ताम् ॐ नागस्तृप्यन्ताम् ॐ व्यांसी तृप्यन्ताम् ॐ गावस्तृप्यन्ताम् ॐ विधियस्तृप्यन्ताम् ॐ विप्रस्तृप्यन्ताम् ॐ यक्षस्तृप्यन्ताम् ॐ भूतानि तृप्यन्ताम् ॐ राक्षसी तृप्यन्ताम् ॐ पिशाचस्तृप्यन्ताम् ॐ सुपर्णस्तृप्यन्ताम् ॐ पावस्तृप्यन्ताम् ॐ एवमन्थानि तृप्यन्ताम्। ॐ शतर्चीनस्तृप्यन्तां तृप्यन्तां मध्यमस्तृप्यन्तां तृप्यन्तां ॐ कृत्मस्तृप्यन्तां तृप्यन्तां ॐ विश्वामित्रा तृप्यतां तृप्यतां ॐ वामदेवा तृप्यतां तृप्यतां ॐ अत्रि तृप्यतां तृप्यतां ॐ भारद्वाजा तृप्यतां तृप्यतां ॐ वशिष्ठ तृप्यतां तृप्यतां ॐ प्रगधस्तृप्यन्तां तृप्यन्तां ॐ पावमानस्तृप्यतां तृप्यतां शुभसूत्रस्तृप्यतां तृप्यतां महासूक्तस्तृप्यतां तृप्यतां सनका तृप्यतां तृप्यतां सननन्दा तृप्यतां तृप्यतां सनत्कुमारा तृप्यतां तृप्यतां सनत्कुमारा तृप्यतां तृप्यतां ॐ कपिलस्तृप्यतां तृप्यतां ॐ बौढस्तृप्यतां तृप्यतां ॐ आसुरी तृप्यतां तृप्यतां पंचशिकस्तृप्यन्तां तृप्यन्ताम्। ॐ सुमन्तु जयमनि वैशम्पेलसूत्र भाष्यम भारत धर्माचार्य तृप्यन्तां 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 जानन्ति बह गर्गतम्य शाकुल्य ब्रव्य माण्डुकेय माण्डुकेय तृप्यन्तां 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 गार्गी वाचक्वणि तृप्यतां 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 वडवापतित्रेहि तृप्यतां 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 सुलभा मैत्रेयी तृप्यतां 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 कलोलल तर्पयामि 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 कौशिकं तर्पयामि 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 महाकौशिकं तर्पयामि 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 भारद्वाजं तर्पयामि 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 पैङ्ग्यं तर्पयामि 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 महापैङ्ग्यं तर्पयामि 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 सुयज्ञं तर्पयामि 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 सांख्यं तर्पयामि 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 ऐत्रेयं तर्पयामि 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 महाऐत्रेयं तर्पयामि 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 शकलं तर्पयामि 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 बाष्कलं तर्पयामि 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 सुजातवक्तं तर्पयामि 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 उदावाहिं तर्पयामि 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 महा उदावाहिं तर्पयामि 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 सौजामिं तर्पयामि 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 शौनकं तर्पयामि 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 अश्वलायनं तर्पयामि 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 ये चन आचार्य ये सर्वे तृप्यन्तु तृप्यन्तु तृप्यन्तु। ॐ यमं तर्पयामि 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 धर्मराजं तर्पयामि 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 मृत्युं तर्पयामि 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 अंतकायं तर्पयामि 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 कालं तर्पयामि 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 सर्वभूतक्षयं तर्पयामि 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 वैवस्वतं तर्पयामि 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 औदावरं तर्पयामि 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 धनं तर्पयामि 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 नीलं तर्पयामि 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 परमेष्ठिनं तर्पयामि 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 वक्रोदरं तर्पयामि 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 चित्रं तर्पयामि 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 चित्रगुप्तं तर्पयामि तर्पयामि तर्पयामि। इसके बाद। ॐ कव्यावळस्तृप्यताम् इदं सहतिलं जलं यमुना जलं वा तस्मै सुदा नमः तस्मै सुदा नमः तस्मै सुदा नमः। सोमस्तृप्यताम् इदं सहतिलं जलं यमुना जलं वा तस्मै सुदा नमः तस्मै सुदा नमः तस्मै सुदा नमः। यमस्तृप्यताम् इदं सहतिलं जलं यमुना जलं वा तस्मै सुदा नमः तस्मै सुदा नमः तस्मै सुदा नमः। आर्यमा तृप्यताम् इदं सहतिलं जलं यमुना जलं वा तस्मै सुदा नमः तस्मै सुदा नमः तस्मै सुदा नमः। ॐ अग्निश्वाता पितरस्तृप्यताम् इदं सहतिलं जलं यमुना जलं वा तेभ्यः सुदा नमः तेभ्यः सुदा नमः तेभ्यः सुदा नमः। ॐ सोमपः पितरस्तृप्यताम् इदं सहतिलं जलं यमुना जलं वा तेभ्यः सुदा नमः तेभ्यः सुदा नमः तेभ्यः सुदा नमः। बृहिषत् पितरस्तृप्यताम् इदं सहतिलं जलं यमुना जलं वा तेभ्यः सुदा नमः तेभ्यः सुदा नमः तेभ्यः सुदा नमः। ॐ ॐ ॐ उशन्तस्तवा निधीमहु शान्तः समिधीमहि उशंषत्वा आवह पितरन् हविषे आतवे आयन्तु न पितर सोमयासो अग्निश्वाता पथिर्देवयाने अस्मिन् यगे स्वधाया मदन्तो धीवृन्तेवन्त्वस्य मानः। ॐ आगच्छन्तु मम सकलयजमान पितरः इमं ग्रहणतुं जलाञ्जलिम्। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य जोगो जॉर्जी नामधेयस्य मम सकलयजमान पितरः इमं ग्रहणतुं जलाञ्जलिम्। ॐ ॐ जोगो कॉन्स्टेंटीन नामधेयस्य ॐ कोमारित्स्याना तात्याना नामधेयस्य कुशाकोवा माया नामधेयस्य कोराब्लेवः मारिया नामधेयस्य मम सकलयजमान पितरः इमं ग्रहणतुं जलाञ्जलिं। वसु अन्तर्गत मुख्ये प्राणान्तर्गत प्रद्युम्नं सुदानमः तर्पयामि सुदानमः तर्पयामि सुदानमः तर्पयामि। रुद्र अन्तर्गत मुख्ये प्राणान्तर्गत संकर्षणं सुदानमः तर्पयामि सुदानमः तर्पयामि सुदानमः तर्पयामि। आदित्यन्तर्गत मुख्ये प्राणान्तर्गत वसुदेवं सुदानमः तर्पयामि सुदानमः तर्पयामि सुदानमः तर्पयामि। ॐ ॐ कश्यप गोत्रोत्पन्नस्य ॐ ॐ आगच्छन्तु मम सकलयजमान पितरः इमं ग्रहणतुं जलाञ्जलिम्। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कोलिगीना अन्ना नामधेयस्य मम सकलयजमान पितरः पेशेव स्टीफन एलेक्सेविच तथा कोलिगीन मिखाइल अनातोलिविच तथा पेशेवा नतालिया ना तथा कोलिगीना अन्ना तथा कोलिगीन अनातोली नामधेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिं। वस्वन्तर्गत मुख्ये प्राणान्तर्गत प्रद्युम्नं सुदानमः तर्पयामि सुदानमः तर्पयामि सुदानमः तर्पयामि। रुद्रान्तर्गत मुख्ये प्राणान् संकर्षणं सुदानमः तर्पयामि सुदानमः तर्पयामि सुदानमः तर्पयामि। आदित्यन्तर्गत मुख्ये प्राणान्तर्गत वसुदेवं सुदानमः तर्पयामि सुदानमः तर्पयामि सुदानमः तर्पयामि। ॐ ॐ आगच्छन्तु मम सकलयजमान पितरः इमं ग्रहणतुं जलाञ्जलिं। कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एलेना एलागीना नामधेयस्य मम सकलयजमान पितरः सैम्योन तिखानोव तथा मिखाइल तथा इवान इलागिन तथा इवान मिखानोव तथा इवान तिखानोव तथा पियोत्र तिखानोव तथा अन्ना तिखानोवा तथा एलेक्सी तिखोनोव तथा एलेक्जेंद्रा एलागीना तथा मिखाइल एलागिन तथा पावेल तिखोनोव तथा निकोलाई तिखोनोव नामधेयस्य तेसिया एलागीना तथा नामधेयस्य मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिम् ॐ वसु अन्तर्गतमुखे प्राणान्तर्गतप्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रा अन्तर्गतमुखे प्राणान्तर्गतसङ्कर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्य अन्तर्गतमुखे प्राणान्तर्गत वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य मिखाइल बेगमा नामनेयस्य मम सकल यजमान पित्रः बेगमा स्वेतलाना तथा शेर्शेनोवः लीडिया तथा शेर्शेनोव लियोनिद तथा शेर्शेनोव एंड्री शेर्शेनेव एंड्री तथा बेगमा पोलिना तथा बेगमा निकोले तथा शेर्शेनोवः वेरा तथा बेगमा याकोव तथा लश्ता बेगा एकातेरिना तथा शेर्शेनेव एकातेरिना नामधेयस्य नामनेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिम् ॐ वसु अन्तर्गतमुखे प्राणान्तर्गतप्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गतमुखे प्राणान्तर्गतसङ्कर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गतमुखे प्राणान्तर्गत वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिम् ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य स्वेतलाना कुज़्नेत्सोवः नामनेयस्य मम सकल यजमान पित्रः एंटोनीना कुज़्नेत्सोवः तथा कुज़्नेत्सोवा निकोले कुज़्नेत्सोव तथा नहीं लगाना तथा शिमोन ज़िरनोव तथा मारिया ज़िरनोवा तथा एलेक्सी मोरोज़ोव तथा अन्ना मोरोज़ोवा तथा तारास ज़िरनोव मम नामनेयस्य नामधेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिम् ॐ वसु अन्तर्गतमुखे प्राणान्तर्गतप्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्र अन्तर्गतमुखे प्राणान् सङ्कर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गतमुखे प्राणं वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य यूलिया पाय्च नामनेयस्य मम सकल यजमान पित्रः एंटोनीना ओलेश्वस्काया तथा एंड्री ओल्शेवस्की तथा इन्ना ओल्शेवस्काया तथा वालेरी ओल्शेवस्की तथा ओपोलिनारिया ज़ारकोवा तथा एग्रफेना तथा अनातोली ज़ारकोव तथा सर्गई ज़ारकोव तथा व्याचेस्लाव ज़ारकोव नामधेयस्य नामनेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिं वसु अन्तर्गतमुखे प्राणान्तर्प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गतमुखे प्राणान्तर्सङ्कर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गतमुखे प्राणां वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओक्साना बुड्ज़िन्स्काया नामनेयस्य मम सकल यजमान पित्रः निकोले श्वागर नामधेयस्य एलेक्जेन्द्रा श्वागर तथा वसीली तस्पुक तथा वैलेंटीना तस्पुक तथा मोइसी ओस्ट्राट्चुक् तथा इरीना ओस्ट्राट्चुक् तथा इरीना मर्चुक् तथा ओवेसी श्वेगर् तथा ओवसई श्वेगर तथा एवडोकिया ओस्ट्राट्चुक् तथा एंड्री ओस्ट्राट्चुक् तथा अन्ना तस्पुक् तथा कॉर्नेई तस्पुक् तथा गैलीना तस्पुक् तथा ओल्गा बुडजिन्स्काया तथा व्लादिमीर बुडजिन्स्की तथा लियोन्टी बुडजिन्स्की तथा नामनेयस्य नामधेयस्य मम सकलयजमान पित्रा इमं ग्रहणतुं जलाञ्जलिं वसुअन्तर्गतमुख्ये प्राणान्तकप्रद्युम्नं सुदानमतर्पयामि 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 रुद्रान्तर्गतमुख्ये प्राणां सङ्कर्षणं सुदानमतर्पयामि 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 आदित्यन्तर्गतमुख्ये प्राणान्तक वसुदेवं सुदानमतर्पयामि सुदानमतर्पयामि सुदानमतर्पयामि। ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य मम सकल यजमान पित्रः इमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एकातेरिना लिसोवेट्स् नामधेयस्य मम सकल यजमान पित्र इमं ग्रहणतुं जलाञ्जलिम्। ॐ कोवलेंको वैलेंटीना तथा वसीली कोवलेंको तथा अनातोली कुलिकोवस्की तथा नतालिया कोवलेंको तथा मिखाइल कोवलेंको तथा एवडोकिया टेरेश्चेंको तथा इवान फंडी तथा याकोव मालेस्की तथा न्यूरा मालेस्काया तथा सर्गेई कुलिकोवत्स्की तथा मार्फा कुलिकोवत्स्काया तथा लिसोवेट्स निकोले तथा लिसोवेट्स ल्यूडमिला तथा सालिकोवः स्वेतलाना तथा सालिकोवः वसीलिसा तथा सालिकोव मैक्सिम तथा गुंटूर एमिल तथा गुंटर एमिल तथा सिदोरोवा मारिया तथा लिसोवेट्स पावेल तथा लिसोवेट्स मारिया तथा गवरीलोव इवान तथा स्मिर्नोव सर्गेई तथा स्मिर्नोव अन्ना तथा स्मिर्नोवा अन्ना तथा गन्ना तथा मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं वसुअन्तर्गतमुख्ये प्राणान्तकप्रद्युम्नं सुदानमतर्पयामि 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 रुद्रान्तर्गतमुख्ये प्राणां सङ्कर्षणं सुदानमतर्पयामि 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 आदित्यन्तर्गतमुख्ये प्राणां वसुदेवं सुदानमतर्पयामि सुदानमतर्पयामि सुदानमतर्पयामि। ॐ ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य गौरिश्चुक् यूलिया नामनेयस्य कश्यप गोत्रोत्पन्नस्य मम सकल यजमान पित्रः रयाबस एवडोकिया तथा फैसेंको उलियाना तथा पैत्रेंको सर्गई तथा पैत्रेंको तातियाना तथा फावड़ा इवान तथा स्वेरेडेंको इवान तथा स्वीरेडेंको गैलिया तथा लोपाता इवान तथा स्वेरेडेंको इवान स्वीरिडेंको गैलिया तथा गवरिश्चुक एकातेरिना तथा गवरिश्चुक निकोले तथा रयाबस सर्गेई तथा गवरिश्चुक कॉन्स्टेंटीन तथा मम नामधेयस्य नामनेयस्य मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं वसुअन्तर्गतमुख्ये प्राणान्तकप्रद्युम्नं सुदानमतर्पयामि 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 रुद्रान्तर्गतमुख्ये प्राणां सङ्कर्षणं सुदानमतर्पयामि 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 आदित्यन्तर्गतमुख्ये प्राणां वसुदेवं सुदानमतर्पयामि सुदानमतर्पयामि सुदानमतर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य आर्टेम मोसेचुक नामधेयस्य मम सकल यजमान पित्रः अल्ला कोज्यू बेर्डा। तथा एलेक्जेण्डर् कोज़्यूबेडा तथा वालिक् मोसेचुक् तथा व्लादिमीर् मक्सिमेङ्को तथा दीना मक्सिमेङ्को तथा इगोर् मक्सिमेङ्को तथा नामधेयस्य नामनेयस्य मम सकल यजमानपित्रा इमं ग्रहणतुं जलाञ्जलिं वसुन्तर्गत मुख्य प्राणान्तर्गत प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि रुद्रान्तर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि आदित्यन्तर मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिम्। ॐ ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एलिना शुबोडर नामधेयस्य मम सकल यजमान पित्रः प्यता एव मिखाइल मैक्सिमोविच नामधेयस्य तथा प्यता एवा एफ्रोसिनिया प्रोलोवना तथा स्लोबोडानिक मारिया इवानोवा तथा इवानोवना तथा स्लोबोडाविनिक टिमोफे किरिलोविच तथा बोल्टियान अलेक्जेंडर फेद्रोसेविच तथा बोल्टियान गैलिना निकितिचीना तथा नामनेयस्य नामधेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिं वसुन्तर्गत मुख्य प्राणान्त प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि रुद्रान्तर्गत मुख्य प्राणान् संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि आदित्यन्तर मुख्य प्राणान् वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य जावादोवस्काया कीरा नामधेयस्य मम सकल यजमान पित्रः जावादोवस्की मिखाइल नामधेयस्य वैलेंटीना नाम तथा एंद्रेई तथा एंटोनिना ड्यूबिक तथा लीडिया बर्ग तथा अलेक्जेंडर बर्ग तथा आंद्रेई जावादोवस्की तथा मारिया जावादोवस्काया तथा मारिया तथा मिखाइल ग्रिगोरिएव तथा याकोव तथा ओल्गा जावादोवस्की तथा इवान ल्यूडविग तथा मारियाना जावादोवस्की तथा शिमोन तथा मारिया जावादोवस्की तथा डैनियल तथा एलेना जावादोवस्की तथा स्टीफन रविच जावादोवस्की तथा नामधेयस्य नामनेयस्य वसु अंतर्गत मुख्य प्राणांतर्गत प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि रुद्र अंतर्गत मुख्य प्राणं संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि आदित्य अंतर्गत मुख्य प्राणं वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं। मम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कुम्पियाक ओल्गा नामधेयस्य मम सकल यजमान पित्रः अन्ना तथा निकोनोर तथा एंटोन तथा प्रोस्कोवेरा तथा प्रोस्कोवेया तथा रोमन तथा अन्ना तथा एफिम तथा मार्टिन तथा निकोलाई तथा वसीली तथा अलेक्जेंडर तथा नामधेयस्य नामनेयस्य नाम अन्ना तथा पेत्रू तथा फियोडोर तथा मारिया तथा दिमित्री तथा तुत्सुक तथा एवदोकिया तथा कुज़्मा तथा इवान तथा मिखाइल तथा पोलोस्काया तिस्सिगङ्कः तथा शिमोन् तथा नामनेयस्य नामधेयस्य मम सकल यजमानपित्रः इमं ग्रहणतुं जलाञ्जलिं मम वसु अन्तर्गतमुख्ये प्राणान्त प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गतमुख्ये प्राणान् सङ्कर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गतमुख्ये प्राणान् वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमानपित्रः इमं ग्रहणतुं जलाञ्जलिं मम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कोमाश्को अन्ना नामनेयस्य मम सकल यजमानपित्रः कोमाश्को वैलेन्तीना तथा कोमाश्को इवान तथा कोमाश्को एवगेनी तथा कोमाश्को एलेक्सी तथा डोल्जेंको लियोन्ती तथा डोल्जेंको वैलेन्तीना तथा डोल्जेंको फैक्लिनिया तथा डोल्जेंको इगोर तथा डोल्जेंको टिमोफे तथा इग्नात्सेवः यूलिया तथा डोल्जेंको एलेना तथा गुरोवः एलेना तथा गुरुवा एलेक्जेंड्रा डोल्जेंको वैलेन्तीना तथा डोल्जेंको एलेना तथा मम सकल यजमानपित्रः नामधेयस्य नामनेयस्य मम सकल यजमानपित्रा इमं ग्रहणतुं जलाञ्जलिं वसुअन्तर्गतमुख्ये प्राणान्त प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गतमुख्ये प्राण सङ्कर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गतमुख्ये प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमानपित्रः इमं ग्रहणतुं जलाञ्जलिं मम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य अलेक्जेंडर नामधेयस्य मम सकल यजमानपित्रः अलेक्जेंडर तथा मिखाइल तथा नामधेयस्य नामनेयस्य वसु अन्तर्गतमुख्ये प्राणान्तर्गतप्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गतमुख्ये प्राणसङ्कर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गतमुख्ये प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमानपित्रः इमं ग्रहणतुं जलाञ्जलिं मम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य स्वेतलाना मार्कोवा नामनेयस्य मम सकल यजमानपित्रः शुल्गिन् यूरी नाम तथा शुल्गिना स्वेतलाना तथा शुल्गिन् व्लादिमीर तथा शुल्गिना तमारा तथा क्रावचेंको एलेक्सी तथा क्रावचेंको एवदोकिया तथा क्रावचेंको फेनिया तथा क्रावचेंको इवान तथा डेनिलेंको अकाकी तथा डेनिलेंको फेदोसिया तथा मार्को विक्टर तथा मार्कोवा एकातेरिना तथा मार्कोवा वेरा तथा यूरी तथा मम सकल यजमानपित्रा नामधेयस्य नामनेयस्य वसुअन्तर्गतमुख्ये प्राणान्तर्गतप्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गतमुख्ये प्राणान् सङ्कर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गतमुख्ये प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ॐ आगच्छन्तु मम सकल यजमानपित्रः इमं ग्रहणतुं जलाञ्जलिं मम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य आइरीन सावुनोव नामधेयस्य मम सकल यजमानपित्रः एलेना तथा विक्टर तथा व्लादिमीर तथा नामधेयस्य नामनेयस्य मम सकल यजमानपित्रा इमं ग्रहणतुं जलाञ्जलि वसुअन्तर्गतमुख्ये प्राणप्रद्युम्नं सुदानं तर्पयामि सुदानं तर्पयामि सुदानं तर्पयामि। रुद्रान्तर्गतमुख्ये प्राणसङ्कर्षणं सुदानं तर्पयामि सुदानं तर्पयामि सुदानं तर्पयामि। आदित्यन्तर्गतमुख्ये प्राण वसुदेवं सुदानं तर्पयामि सुदानं तर्पयामि सुदानं तर्पयामि। ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य लिंकोवा एकातेरिना नामनेयस्य मम सकल यजमानपित्रः तात्याना तथा रोजा तथा अनातोली तथा निकोले तथा एलिसेवेता तथा अनातोली तथा विक्टर तथा नामधेयस्य नामनेयस्य वसुन्तर्गत मुख्य प्राण प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रांतर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यंतर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ अं आगच्छन्तु मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य पोज्न्याकोव सर्गै नामधेयस्य मम सकल यजमान पित्रः पोज्न्याकोव व्लादिमीर ना तथा पोज्न्याकोव अलेक्जेंडर तथा इलिचेव इवान तथा इलिचेव इवान तथा पोज्न्याकोवा अलेक्जेंड्रा तथा इलिचेवा क्लावदिया तथा इलिचेव वसीली तथा कोलेस्निकोव वसीली तथा कोलिचेवा अगापिया तथा कोलेस्निकोवः नतालिया तथा इलिचेव याकोव तथा पैत्र तथा कोलेस्निकोव सर्गई तथा एलेक्सी तथा कोलेस्निकोव अलेक्जेंडर तथा इलिचेवा एवगेनिया तथा पावलोवा वैलेंटीना तथा पावलोव वैत्या तथा नामधेयस्य नामनेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिं वसुन्तर्गत मुख्य प्राण प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रांतर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यंतर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य तात्याना मत्वे युष्किन् नामधेयस्य मम सकल यजमान पित्रः मिखाइल तथा तेसिया तथा मत्वे युष्किन् वसीली तथा मत्वे युष्किन् अग्रफेना तथा सिंडीव अकीम तथा सिंडीवा अग्रफेना तथा स्कालेन दिमित्री तथा स्कालेन अन्ना तथा स्कालिन इवान तथा स्कालिन एफ्रोसीनिया तथा सिरोटकिन लजार तथा सिरोटकीना फेदोरा तथा नामधेयस्य नामनेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिं वसुन्तर्गत मुख्य प्राण प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रांतर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यंतर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। इसमें पानी दे देना। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिम् ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य उक्लेबा डेविड नामधेयस्य मम सकल यजमान पित्रः तस्निया उक्लेबा तथा वक्तन उक्लेबा तथा शल्व उक्लेबा तथा शल्व उक्लेबा तथा नोरा फोमिना तथा जॉर्ज फोमिन तथा जूलिएटा शमाई द्रोज़दोवस्की तथा अम्बाकोव जोर्जोलियानी तथा युफजुफ शमाई तथा युफजुफ समाई तथा इलिया जेटेवलिन तथा नामधेयस्य नामनेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलाञ्जलिं वसुन्तर्गत मुख्य प्राणान्त प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रांतर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यंतर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ आगच्छन्तु मम सकल यजमानपित्रः इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य आर्हिपेङ्को तात्याना नामनेयस्य मम सकल यजमानपित्रः ओबुखोव वसीली तथा ओबुखोवा अन्ना तथा ओबुखोव विक्टर तथा कुर्नोसेंको तथा कुर्नोसेंको तमारा तथा कुर्नोसेंको अबुखोवा तथा तमारा तथा कुज़नेत्सोवा मारिया तथा कुज़नेत्सोवा शिमोन तथा कुज़नेत्सोव पावेल तथा नामधेयस्य नामनेयस्य वसु अंतर्गत मुख्य प्राणांतर प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि रुद्रांतर्गत मुख्य प्राणांतर संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि आदित्य अंतर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य यूरासोवा एकातेरिना नामनेयस्य मम सकल यजमान पित्रः यूरासोवा तातियाना तथा यूरासोव अलेक्जेंडर तथा अनास्तासिया तथा मिखाइल तथा क्लियामकोव एवगेनी तथा क्लियामकोव निकोले तथा क्लियामकोवः अनफीसा तथा क्लियामकोव इसाक तथा क्लियामकोव निकोले तथा पेत्रोवा अन्ना तथा मेजेंसेव गेनाडी तथा मेजेंसेव निकोले तथा मेजेंसेव वसीली तथा मेजेंसेव व्लादिमीर तथा मेजेंसेवः जोया तथा शाबानोवा मारिया तथा शाबानोव मटवे तथा खोम्याकोवा लारिसा तथा ट्रोफिम तथा एवदोकिया तथा मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं नामधेयस्य नामनेयस्य मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिं वसुअन्तर्गत मुख्य प्राण प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि रुद्रान्तर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि आदित्य अंतर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य वसील्केविच अलेक्जेंडर नामधेयस्य मम सकल यजमान पित्रः वासिल्केविच लियोनिद नामधेयस्य वोस्कान्यान तमारा नामधेयस्य तस्सुकानोव विक्टर तथा नामधेयस्य नामनेयस्य वसुअन्तर्गत मुख्य प्राणान्तक प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि रुद्र अंतर्गत मुख्य प्राणान् संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि आदित्य अंतर्गत मुख्य प्राणान् प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य लोजिंस्काया अन्ना नामनेयस्य मम सकल यजमान पित्रः लोजिंस्काया लोजिंस्काया तारास तथा लोजिंस्काया वैलेंटीना तथा इवानित्सा वसीली तथा इवानित्सः वैलेंटीना तथा नामधेयस्य नामनेयस्य वसुअन्तर्गत मुख्य प्राणान्तर्गत प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि रुद्र अंतर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि आदित्य अंतर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ॐ ॐ आगच्छन्तु मम सकलयजमानपित्रा इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य। कौन सा नंबर है? 'स्तुकीना मरीना नामनेयस्य मम सकलयजमानपित्रः अतामन्युक् एलेक्सी तथा अतामन्युक् पेत्र तथा अतामन्युक् मिखाइल तथा वेरा तथा गैलीना तथा अनातोली तथा अन्ना तथा एलेना तथा स्टीफन तथा जिनोवी तथा लीना तथा वाल्या तथा गैलिया तथा नामधेयस्य नामनेयस्य वसुअन्तर्गत मुख्य प्राणान्तर्गत प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकलयजमानपित्रः इमं ग्रहणतुं जलाञ्जलिमं कश्यप गोत्रोत्पन्नस्य मम यजमानस्य अनास्तासिया टिमोफीवा नामनेयस्य मम सकलयजमानपित्रः ईलिया तथा अनास्तासिया तथा व्लादिमीर तथा अनास्तासिया तथा एंटोन तथा एकातेरिना तथा वसीली तथा जोसेफ तथा व्लादिमीर तथा एवगेनिया तथा बोरिस तथा एलेक्सी तथा लेनिया तथा मनेफा तथा वैलेंटीना तथा रायसा तथा इग्नाट तथा अन्ना तथा वसीली तथा इवान तथा वैलेंटीना तथा लियोनिद तथा स्टीफन तथा ओल्गा तथा वालेरी तथा नामधेयस्य नामनेयस्य मम सकलयजमानपित्रा इमं ग्रहणतुं जलाञ्जलि वसुअन्तर्गत मुख्य प्राण प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकलयजमानपित्रः इमं ग्रहणतुं जलाञ्जलिम् ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओक्साना इवानोवा नामनेयस्य मम सकलयजमानपित्रः इवानोवा झेनिया तथा ज़न्सेव इवान तथा कज़न्सेव इवान तथा शिल्किन जेनिस तथा शिल्किना मारिया तथा शिल्किन डेनिस तथा शिल्किन जेनिस तथा शिल्किन गुंटार्स तथा अमालिया तथा कॉन्स्टेंटीन तथा नामधेयस्य नामनेयस्य मम सकलयजमानपित्रा इमं ग्रहणतुं जलाञ्जलिं मम वसुअन्तर्गत मुख्य प्राण प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ॐ ॐ आगच्छन्तु मम सकलयजमानपित्रः इमं ग्रहणतुं जलाञ्जलिं मम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य धर्मेन्द्र सवानी नामधेयस्य मम सकलयजमानपित्रः इमं ग्रहणतुं जलाञ्जलिम् ॐ कालूभाई तथा ॐ श्यामजी भाई तथा ॐ धमजी भाई तथा ॐ गंगजी बाई तथा ॐ रामजी बाई तथा ॐ मूलजी भाई तथा ॐ सवजी भाई तथा ॐ पुरुषोत्तम भाई तथा ॐ मनु भाई तथा ॐ जयंती भाई तथा ॐ अल्पेश भाई तथा ॐ कालू भाई सवानी तथा। ओम हरजी भाई धामेलिया तथा ओम नाथूबाई धामेलिया तथा नामधेयस्य नामनेयस्य वसु मम सकल यजमान पित्रा इमं ग्रहणतुं जलांजलि वसुन्तर्गत मुख्य प्राण प्रद्युम्नं सुधानम तर्पयामि सुधानम तर्पयामि सुधानम तर्पयामि। रुद्रान्तर्गत मुख्य प्राणान्तरं संकर्षणं सुधानम तर्पयामि सुधानम तर्पयामि सुधानम तर्पयामि। आदित्यन्तर्गत मुख्य प्राण वसुदेवं सुधानम तर्पयामि सुधानम तर्पयामि सुधानम तर्पयामि। ओम ओम आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलांजलि मम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य गुच्बी लेक मैट नामधेयस्य मम सकल यजमान पित्रः एरिक नायल तथा एरिक इस्माइल तथा गुच्बी लेक हैरी तथा गुच्बी लेक इल्हान तथा नामधेयस्य नामनेयस्य ओम मम सकल यजमान पित्रा इमं ग्रहणतुं जलांजलिं वसुअन्तर्गत मुख्य प्राण प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ओम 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 आगच्छन्तु मम सकल यजमान पित्रः इमं ग्रहणतुं जलांजलिं मम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओलेसः डब नामधेयस्य मम सकल यजमान पित्रः पियोत्र डब तथा मिखाइल तथा मैत्रोन तथा डेनिस तथा शिमोन तथा ओकुलिना तथा पेलागेया तथा पावेल कास्यानोव तथा प्रस्कोव्या कास्यानोवः तथा मारिया रुबलेवः तथा इवान तथा अनास्तासिया तथा अफांसी तथा एलेना तथा इवान तथा अन्ना चिस्लोवा तथा निकिता चिस्लोव तथा मार्फा चिस्लोवा तथा नामधेयस्य नामनेयस्य मम सकल यजमान पित्रा इमं ग्रहणतुं जलांजलिं वसुन्तर्गत मुख्य प्राणान्त प्रद्युम्नं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। रुद्रान्तर्गत मुख्य प्राण संकर्षणं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। आदित्यन्तर्गत मुख्य प्राण वसुदेवं सुदानम तर्पयामि सुदानम तर्पयामि सुदानम तर्पयामि। ओम ओम उदीरतामब्वरा उत्परासा उन्मध्यमा पितरा सोमया सह असुं य यूर्वित्तज्ञासते नो अवन्तु पितरो हवेषु। पितृभ्यः सुदायेभ्यः सुदा नमः, पितामहेभ्यः सुदायेभ्यः सुदा नमः, प्रपितामहेभ्यः सुदायेभ्यः सुदा नमः। ये च पितरो ये च नेहा यश्च विद्वा ऊचाना प्रविद्वं तं हि वेतता यतीते चादवेदं सुधाभियज्ञं सुकृतं युजस्वः। ओम नमो वः पितरो रसाय वे नमो वः पित्राशीषाय नमो वः पितरो जीवाय नमो वः पित्रा सुधाय नमो वः नम पित्रो घोराय नमो वः पित्रो मन्वे नमो वः पित्रः पित्रो नमो वः घ्नन् पित्रो दत्तसत्तो वा पित्रो देशमेत पितृवासः। ओम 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 देवासुरा तथा यक्षा नागा गंधर्व राक्षसा पिशाचा गुहिका सिद्धा कुष्माण्डस्थरव खगाः जलेचरा भूनिलया वायवाधारश्च जन्त्वा तप्तिमेति पर्यान्तु वाशु मद्दते नाम्बुलाखिला। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। ओम ॐ नरकेषु समस्तेषु यातनासु च ये स्थिता तेषां मया यना एतादीदियले सलिलं मया ये बान्धवा बान्धवश्चैव ये न जन्मनि बान्धवा ये तृप्तिमखिला यान्तु यचस्तोमि वाञ्छिता ये मे कुले लुप्तपिण्डा पुत्रद्वारा विवर्जिता तेषा इदत्मक्षं दीदमस्तु तिलोदकम् आब्रह्मस्तम्भपर्यन्तं देवर्षि पितृमानवा तृप्यन्तु पितरा सर्वे मातृमाता दया अतितुकुलकोटीनां सप्तदीपानिवासिनम् आब्रह्मभुवनालोके दीदमस्तु तिलोदकं। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। ॐ ॐ ये के च स्मत्कुले जाता अपुत्रा गोत्रिणो मता ये ग्रहन्तु मया दत्ता सूतनिष्पिण्डनोदकं। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। ॐ भीष्म शान्तनवो वीरा सत्यवादी जितेन्द्रिया अभिरा वीरवाप्नोतु पुत्रपात्रां चिरां क्रियां। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण। ॐ ध्याय सदा सवित्रमण्डलमध्यवर्ती नारायणा सरसिजासन्नविष्टः केयूर्वान् मकरकुण्डलवान् किरीटहारि हिरण्यमय वपुर्धृतशङ्खचक्रः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। ॐ ध्याय सदा सवित्रमण्डलमध्यवर्ती नारायणा सरसिजासन्नविष्टा केयूर्वान् मकरकुण्डलवान् किरीटहारि हिरण्यमय वपुर्धृतशङ्खचक्रः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। ॐ ॐ अपवित्र पवित्रो वा सर्वावस्थां गतोऽपि वा या स्मरेत् पुण्डरीकाक्षं सा वाभ्यन्तरः शुचिः। ॐ भूविष्णु आहवायामि भो स्थापयामि सपूजयामि। ॐ शशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकास्तुभयश्रियं नमामि विष्णु शिरसा चतुर्भुजं। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृदयात्यगम्यं वन्दे विष्णुभवहरं सर्वलोकैकनाथं। शुक्लाम्बरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य जोगोव जॉर्जी नामधेयस्य पिता पितामह प्रपितामह अत्रावने निजवते स्वदा नमः। ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य जोगोव जॉर्जी नामधेयस्य मम सकल यजमान पित्रः नानानामनेयस्य नानागोत्रोत्पन्नस्य। नानागोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा तृप्यतामिदं रुद्ररूपस्रुद्ररूपा तृप्यतामिदम् आदित्यरूपसादित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावनधाम्नि यमुनाय पश्चिमतटतीरे सह पिण्डं तस्यै सुदा नमः सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कोलिगीना अन्ना नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कोलिगीना अन्ना नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा तृप्यतामिदं रुद्ररूपस्रुद्ररूपा तृप्यतामिदम् आदित्यरूपसादित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावनधाम्नि यमुनाय पश्चिमतटतीरे सह पिण्डं तस्यै सुदा नमः सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एलिना एलागीना नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एलिना एलागीना नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा तृप्यतामिदं रुद्ररूपस्रुद्ररूपा तृप्यतामिदम् आदित्यरूपसादित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावनधाम्नि यमुनाय पश्चिमतटतीरे सह पिण्डं तस्यै सुदा नमः सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य मिखाइल बेगमा नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य मिखाइल बेगमा नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा तृप्यतामिदं रुद्ररूपस्रुद्ररूपा तृप्यतामिदम् आदित्यरूपसादित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावनधाम्नि यमुनाय पश्चिमतटतीरे सह पिण्डं तस्यै सुदा नमः सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य स्वेतलाना कुज़्नेत्सोवः नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य स्वेतलाना कुज़्नेत्सोवा नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा तृप्यतामिदं रुद्ररूपस्रुद्ररूपा तृप्यतामिदम् आदित्यरूपसादित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावनधाम्नि यमुनाय पश्चिमतटतीरे सह पिण्डं तस्यै सुदा नमः सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य यूलिया पाइचा नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य यूलिया पाइचा नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा तृप्यतामिदं रुद्ररूपस्रुद्ररूपा तृप्यतामिदम् आदित्यरूपसादित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावनधाम्नि यमुनाय पश्चिमतटतीरे सह पिण्डं तस्यै सुदा नमः सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओक्साना बुड्जिन्स्काया नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओक्साना बुड्जिन्स्काया नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा तृप्यतामिदं रुद्ररूपस्रुद्ररूपा तृप्यतामिदम् आदित्यरूपसादित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावनधाम्नि यमुनाय पश्चिमतटतीरे सह पिण्डं तस्यै सुदा नमः सह पिण्डं तस्मै सुदा नमः। ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एकातेरिना लिसोवेत्स् नामनेयस्य पिता पितामह प्रपितामह अत्रावनिज्वते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एकातेरिना लिसोवेत्स् नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सैतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुदा नमः, सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य गौरिश्चुक यूलिया नामनेयस्य पिता पितामह प्रपितामह अत्रावने निज्वते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य गौरिश्चुक यूलिया नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुदा नमः, सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य आर्टेम मोसेचुक नामधेयस्य पिता पितामह प्रपितामह अत्रावने निज्वते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य आर्टेम मोसेचुक नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुदा नमः, सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एलेना शुबोर्ड नामनेयस्य पिता पितामह प्रपितामह अत्रावने निज्वते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य एलेना शुबोर्ड नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुदा नमः, सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ज्वादोवस्काया कीरा नामधेयस्य पिता पितामह प्रपितामह अत्रावने निज्वते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ज्वादोवस्काया कीरा नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुदा नमः, सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कुम्प्याक ओल्गा नामनेयस्य पिता पितामह प्रपितामह अत्रावने निज्वते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कुम्प्याक ओल्गा नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुदा नमः, सह पिण्डं तस्मै सुदा नमः। ॐ ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कोमाश्को अन्ना नामनेयस्य पिता पितामह प्रपितामह अत्र वने निज्वते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य कोमाश्को अन्ना नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य मम सकल यजमा अमावस्या तिथो वसुरूपस वसुरूपा तृप्यतामिदं रुद्ररूपस रुद्ररूपा तृप्यतामिदम् आदित्यरूपस आदित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्ने यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य अलेक्जेण्डर नामधेयस्य पिता पितामह प्रपितामह अत्र वने निज्वते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य अलेक्जेण्डर नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथो वसुरूपस वसुरूपा तृप्यतामिदम् आदित्यरूपस आदित्यरूपा तृप्यतामिदं सह रुद्ररूपस रुद्ररूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्ने यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। थोड़ा आगे कर देना ये दीपक थोड़ा आगे। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य, ये दीपक थोड़ा यहाँ रख दो आगे। स्वेतलाना मार्कोवा नामनेयस्य पिता पितामह प्रपितामह अत्रावने निज्वते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य श्वेतलाना मार्कोवा नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथो वसुरूपस वसुरूपा तृप्यतामिदं रुद्ररूपस रुद्ररूपा तृप्यतामिदम् आदित्यरूपस आदित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्ने यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य आइरिन सावुनोव नामधेयस्य पिता पितामह प्रपितामह अत्र वने निज्वते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य आइरिन सावुनोव नामधेयस्य मम सकल यजमान पित्रा नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथो वसुरूपस वसुरूपा तृप्यतामिदं रुद्ररूपस रुद्ररूपा तृप्यतामिदम् आदित्यरूपस आदित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्ने यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य लिंकोवा एकातेरिना नामनेयस्य पिता पितामह प्रपितामह अत्र वने निज्वते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य लिंकोवा एकातेरिना नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथो वसुरूपस वसुरूपा तृप्यतामिदं रुद्ररूपस रुद्ररूपा तृप्यतामिदम् आदित्यरूपस आदित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्ने यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य पंस्द्यान्याकोव सर्गै नामधेयस्य पिता पितामह प्रपितामह अत्र वने निज्वते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य पस्द्यन्याकोव सर्गै नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथो वसुरूपस वसुरूपा तृप्यतामिदं रुद्ररूपस रुद्ररूपा तृप्यतामिदम् आदित्यरूपस आदित्यरूपा तृप्यतामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्ने यमुनाय पश्चिमतटीरे सह पिण्डं तस्मै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य तात्याना मत्वेयुष्किन् नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य तात्याना मत्वेयुष्किन् नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूप स्वस्वरूपा त्रिपितामिदं रुद्ररूप त्रिपितामिदम् आदित्यरूप त्रिपितामिदं सैतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुना पश्चिमतटे सह पिण्डं तस्मै सुदा नमः। सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य उक्लेबः डेविड् नामधेयस्य मम सकल यजमान पितरः नाना नाम पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य उक्लेबः डेविड् नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूप स्वस्वरूपा त्रिपितामिदं रुद्ररूप त्रिपितामिदम् आदित्यरूप त्रिपितामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धामने यमुनाय पश्चिमतटे सह पिण्डं तस्मै सुदा नमः। सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य अर्किपेङ्को तात्याना नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य अर्किपेङ्को तात्याना नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूप स्वस्वरूपा त्रिपितामिदं रुद्ररूप त्रिपितामिदम् आदित्यरूप त्रिपितामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटे सह पिण्डं तस्मै सुदा नमः। सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य यूरासोवा एकातेरिना नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य यूरासोवा एकातेरिना नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूप स्वस्वरूपा त्रिपितामिदं रुद्ररूप त्रिपितामिदम् आदित्यरूप त्रिपितामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटे सह पिण्डं तस्मै सुदा नमः। सह पिण्डं तस्मै सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य वसील केविच अलेक्जेंडर नामधेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य वसील केविच अलेक्जेंडर नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्यातिथो वसुरूप स्वस्वरूपा त्रिपितामिदं रुद्ररूप त्रिपितामिदम् आदित्यरूप त्रिपितामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुनाय पश्चिमतटे सह पिण्डं तस्मै सुदा नमः। सह पिण्डं तस्मै सुदा नमः। प्रभु दीपक और निकालो। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य लोजिंस्काया अन्ना नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य लोजिन्स्काय अन्ना नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथौ वसुरूपस्तृप्तामिदं रुद्रूपसरुद्रूपत्रिपितामिदमादित्यरूपसादित्यरूपत्रिपितामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम यमुना पश्चिमतटीरे सह पिण्डं तस्यै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। निकालो 12। 10 10। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य सुट्कीना मरीना नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य शुट्कीना मरीना नामनेयस्य मम सकल यजमान पित्रा नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथौ वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम यमुना पश्चिमतटीरे सह पिण्डं तस्यै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ओम भरो इन्हें भरो प्रभु, पानी भरो पानी। ओम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य अनास्तासिया टिमोफीवा नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुधा नमः। ओम कश्यप गोत्रोत्पन्नस्य मम यजमानस्य अनास्तासिया टिमोफीवा नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथौ वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम यमुना पश्चिमतटीरे सह पिण्डं तस्यै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओक्साना इवानोवा नामनेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओक्साना इवानोवा नामनेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथौ वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम यमुना पश्चिमतटीरे सह पिण्डं तस्यै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य धर्मेन्द्र सवानी नामधेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य धर्मेन्द्र सवानी नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथौ वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम यमुना पश्चिमतटीरे सह पिण्डं तस्यै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य गुच्बीलेक मैट नामधेयस्य पिता पितामह प्रपितामह अत्रावने निजवते सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य गुच्बीलेक मैट नामधेयस्य मम सकल यजमान पितरः नाना नामनेयस्य नाना गोत्रोत्पन्नस्य अमावस्या तिथौ वसुरूपस्वसुरूपा त्रिपितामिदं रुद्रूपसरुद्रूपा त्रिपितामिदम् आदित्यरूपसादित्यरूपा त्रिपितामिदं सह तिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम यमुना पश्चिमतटीरे सह पिण्डं तस्यै सुधा नमः। सह पिण्डं तस्मै सुधा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओलेसः डब नामधेयस्य पिता पितामह प्रापितामह अत्रावने निज्वते सुदा नमः। ॐ कश्यप गोत्रोत्पन्नस्य मम यजमानस्य ओलेसः डब् नामधेयस्य मम सकल यजमान पितरः नानानामनेयस्य नानागोत्रोत्पन्नस्य अमावस्या तिथौ वसुरूपस्वरूपात्रिपितामिदं रुद्रूपस्रुद्रूपात्रिपितामिदम् आदित्यरूपसादित्यरूपात्रिपितामिदं सहतिलं पिण्डं भूमण्डले जम्बूद्वीपे भरतखण्डे भारतवर्षे उत्तरप्रदेशे मथुरामण्डले वृन्दावन धाम्नि यमुना पश्चिमतटीरे सह पिण्डं तस्मै सुदा नमः। सह पिण्डं तस्मै सुदा नमः। ॐ पितृवंशे मृता ये च मातृवंशे च ये मृता गुरु सुसूर बान्धूनां ये चान्ये बान्धवा मृता ये मे कुले लुप्तपिण्डा पुत्रद्वारा विवर्जिता क्रियालोपगता चैव ज्ञाता अङ्गता पङ्गवा तथा विरूपायां गर्भच ज्ञाता अङ्गता कुले मम धर्मपिण्डो मया दत्तमक्षया जम्बू प्रतिष्ठिताम्। हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे। कपूर देना, एक कपूर कपूर। ओम थोड़ा पुष्प दे देना, थोड़ा सा देना। ओम इदं पुष्प, ओम इदं आसनं सुधाय नमः। स्वागतं सुस्वागतं सुधाय नमः। ओम एतत्पाद्यं सुधाय नमः। ओम ओम इदं अर्घ्यं सुधाय नमः। ओम इदं आचमनीयं सुधाय नमः। ओम ईशा मधुपर्कं सुधाय नमः। ओम इदं गन्धोदक स्नानं सुधाय नमः। ओम इदं शुद्धोदक स्नानं सुधाय नमः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले सिमिन् कुरुम। ओम शुद्धोदक स्नानं सुधाय नमः। ओम इदं वस्त्रं सुधाय नमः। ॐ इदं वस्त्रं सुधाय नमः। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यं सहजं पुरस्तात् आयुष्यमुग्रं प्रतिमुञ्च शुभ्रमं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं सुधाय नमः। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यं सहजं पुरस्तात् आयुष्यमुग्रं प्रतिमुञ्च शुभ्रमं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं सुधाय नमः। ॐ यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यं सहजं पुरस्तात् आयुष्यमुग्रं प्रतिमुञ्च शुभ्रमं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतं सुधाय नमः। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यं सहजं पुरस्तात् आयुष्यमुग्रं प्रतिमुञ्च शुभ्रमं यज्ञोपवीतं बलमस्तु तेजः। ॐ श्रीखण्डं चन्दनं दिव्यं गन्धाढे सुमनोहरं विलेपं सुश्रेष्ठां चन्दनं प्रतिगृह्यतां। चन्दनं सुधाय नमः। ॐ इदं चन्दनं सुधाय नमः। ॐ अक्षताश्च सुरश्रेष्ठा कुङ्कुमाक्त्या सुशोभिता मया निवेदिता भक्त्या ग्रहणा परमेश्वर अक्षतां सुधाय नमः। ॐ इदम् इत्रं सुधाय नमः। ॐ माल्यादीनि सुगन्धीनि माल्यत्यादीनि वे प्रभु मया हर्तानि पुष्पाणि पूजार्थं प्रतिगृह्यतां। पुष्पं सुधाय नमः। ॐ वनस्पतिरसोद्भूतो गन्धाढे गन्धमुत्तमम् आद्र्यं सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ॐ स्वप्रकाशो महातेजा सर्वस्तिमिरापः साभाभ्यन्तरः ज्योतिर्दीपोऽयं प्रतिगृह्यतां। चन्द्रमा मनसो जाता चक्षु सूर्यो अजायता मुखादीन्द्रश्च अग्निश्च प्राणाद्वायुर्जायता अग्निर्महि गगनमम्बुमुर्दिश्य कालसन्मनसीत जगत्रियाणि यस्माद्भवन्ति विवन्ति विशन्ति यं चः गोविन्दमादिपुरुषं तमहं भजामि। प्रत्यक्षदीपं सुधाय नमः। ॐ यज्ञेन ॐ नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। ॐ नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। नाभ्य आसीदन्तरिक्षणं शीर्ष्णो द्यो संवृत्तः पद्भ्यां भूमिर्दिशा तथा श्रोतागुम् अकल्पयन्नः। ॐ ॐ पुङ्गीफलम्। ॐ ॐ प्राणाय स्वाहां अपानाय स्वाहां समानाय स्वाहां उदानाय स्वाहां व्यानाय स्वाहां ब्रह्मणे स्वाहा। मदे मदे आचमनीयं सुधाय नमः, नैवेद्यं सुधाय नमः, फलं सुधाय नमः। ॐ पुङ्गीफलं महादिव्यं नागवल्ली दुलेरितम् एलादिचूर्णसंयुक्तां ताम्बूलं प्रतिगृह्यतां ताम्बूलं सुधाय नमः। पुङ्गीफलं महादिव्यं नागवल्ली दुलेरितम् एलादिचूर्णसंयुक्तां ताम्बूलं प्रतिगृह्यतां ताम्बूलं सुधाय नमः। ताम्बूलनुप्रान्ते एकाचमनीयं सुधाय नमः। ॐ दक्षिणा प्रेमसहिता यथाशक्ति समर्पिता अनन्तफलदायना ग्रहणा परमेश्वरा द्रव्यदक्षिणां सुधाय नमः। ॐ कदलीगर्भसम्भूतं कपूरं तु प्रदीपितम् आरार्तिकं अहं कुर्वे पश्यं मे वरदो भव। ॐ ध्याय सदा सवित्रमण्डलमध्यवर्ती नारायण सरसिज सन्नविष्टः केयूर्वान् मकरकुण्डलवान् किरीटः हिरण्यमय वपुर्धतशङ्खचक्रः आरार्तिकं सुधाय नमः। ॐ यज्ञेन यज्ञमयजन्त देवस्थानि धर्माणि प्रथमानि आसन् तेहनाकं महिमा सचेत्र पूर्वे सद्यशन्ति देवः पुष्पाञ्जलिं सुधाय नमः। ॐ ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य च नमः स्वाय सुधाय नित्यमेव नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य च नमः स्वाय सुधाय नित्यमेव नमो नमः। देवताभ्यः पितृभ्यश्च महायोगिभ्य च नमः स्वाय सुधाय नित्यमेव नमो नमः। ॐ असीपत्रे वने घोरे कुम्भीपाते च ये गता तेषा उद्धारणार्थ ये तेभ्यः पिण्डं ददाम्यहम्। ॐ पशुयोनि गता यक्ष पक्षिकीट सरीसृप अथवा वृक्षयोनिश ये तेभ्यः पिण्डं ददाम्यहम्। ॐ अनेकरूपयातना संस्थापित लोके च ये गता तेषा उद्धारणार्थ ये तेभ्यः पिण्डं ददाम्यहम्। ॐ अनाधिनिधनो देवा शङ्खचक्रः गदाधर अक्षया पुण्डरीकाक्षं प्रेतपितृमोक्षप्रदो भव आतसी पुष्पशङ्काशं पीतवास समुच्चतं ये नमस्यति गोविन्दं नातेषा विद्यते भयं कृष्ण कृष्ण कृपालब्धं तं गतिर्नां गतिर्भव संसारे नम ज्ञान प्रसिद्ध परमेश्वर नारायण सुश्रेष्ठ लक्ष्मीकान्तं जना अनेन तर्पणार्थ प्रेतपितृमोक्षप्रदो भव। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। ॐ यानि कानि च चापा ॐ यानि कानि पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणे प्रदे प्रदे। ॐ छत्र चामर व्यञ्जनवाद नित्यगीत समस्त राजोच्चार्थे अक्षतां समर्पय अक्षतां सुधाय नमः। ॐ कावेरी विरजात चातु कपिला मिश्रितं प्रतिगृह्यताम् अर्घ्यं ददाम्यहम् अर्घ्यं सुधाय नमः। ॐ अस्मिन् कृते श्री श्री पितृतर्पण पिण्डदान कर्मणाख्यं कर्मणि ॐ अंगहीनं क्रियाहीनं मंत्रहीनं विधिहीनं च यद्भवेत् अस्तु तत्सर्व अच्छितं कृष्णकारस्य प्रसादतम् अद्य कृते पितृतर्पण पिण्डदान कर्मणाख्यं कर्मणि यत्किञ्चित् वैगुण्यं जातं तद्दोषप्रशन्नां श्रीकृष्णसमनां करोमि। ॐ वासुदेव परा वेद वासुदेव परमख वासुदेव परा योग वासुदेव परा क्रिया वासुदेव परं ज्ञानं वासुदेव परं तपा वासुदेव पर धर्म वासुदेव परा गतिः। ॐ अस्मत्सर्वयजमानस्य पिता पितामह प्रपितामह कश्यप गोत्रोत्पन्नस्य तथा नाना गोत्रोत्पन्नस्य पिण्डे अत्रावने निजवते सुधा नमः सुधा नमः सुधा नमः सुधा नमः सुधा नमः सुधा नमः। ॐ इति उत्सुज्जः। प्रभुजी पॉज करो। ॐ ध्याय सदा सवित्रमण्डलमध्यवर्ती नारायण सरसिजासन्नविष्टः केयूर्वान् मकरकुण्डलवान् किरीटहारी हिरण्यमय वपुर्धरति शङ्खचक्रः। Hare Krishna. So today is the Shravan Paksh Amavasya. So we have done for our Yajman ancestors Pinddan and Tarpan in Vrindavan, in bank of Yamuna. So we are praying here for Vrindavan that our Yajmanas ancestors get good destination, get Golok Dham. Thank you very much. Hare Krishna. नहीं रहना।